सर्वेषां शुभस्वागतम्। अद्य माननीयस्य भारतदेशस्य प्रधानमन्त्रिणः श्री नरेन्द्रमोदी महोदयस्य सत्यमेव जयते सर्वं राममयम् इति विषयकं सन्देशं शृणुमः। अयि भोः मित्राणि, नमस्काराः। अयोध्यां रामालयस्य उपरि ध्वजारोहणे प्रधानमन्त्री श्री नरेन्द्रमोदी महोदयः अकथयत् यत् शताब्दानां प्राप्तव्रणानि बाधाश्च अधुना गतानि। 500 वर्षात्मकः संकल्पः पूर्णरूपेण साकारो जातः इति प्रधानमन्त्री श्री नरेन्द्रमोदी महोदयः अकथयत्। ध्वजस्य 22x20 तः 12 पाद दीर्घ व्यापकव्याप्तौ ध्वजः 61,100 पाद उच्चतमे देवालयशिखरे प्रधानमन्त्री श्री नरेन्द्रमोदी महोदयः उदतोलयत्। सूर्यवंशवान् श्रीरामः इति कारणतः ध्वजे सूर्यस्य चिह्नं ओं रामराज्याधिकारवृक्षस्य कोविदारवृक्षस्य चिह्नं च स्थापितमस्ति। सुवर्णतन्तुभिः हस्तेन एम्ब्रायडरी कलामाध्यमेन ध्वजं कृतवन्तः। अयं ध्वजः लम्बत्रिकोणाकृतौ अस्ति। जय श्रीराम इति निनादेन मोदी महोदयः स्वप्रसंगं समारभत। धर्मध्वजः न केवलं ध्वजः अस्ति इति सांस्कृतिकपुनर्विकासाय चिह्नमस्ति इति प्रधानमन्त्री श्री नरेन्द्रमोदी महोदयः उद्घोषयत्। नमो नमः। पुनः माननीय प्रधानमन्त्री महोदयस्य श्री नरेन्द्रमोदी महोदयस्य अपरेण सन्देशेन पुनः मिलामः। तावत् शुभमस्तु। नमो नमः।